भक्तामरप्रणतमौलिमणिप्रभाणामुद्योतकं दलितपापतमोवितानं सम्यक् प्रणम्य जिनपादयुगं युगादावालम्बनं भवजले पततां जनानां। यः संस्तुतः सकलवाङ्मयतत्त्वबोधादुद्भूतबुद्धिपटुभिः सुरलोकनाथे स्तोतैर्जगद्धृदयचित्तहरेरुद्वारे स्तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रं। बुद्ध्या विनापि विबुधाचिदपादपीठ स्तोतुं समुद्यतमतिरविगतत्रपोऽहं बालं विहाय जलसंस्थितमिन्दुबिम्बमन्यः क इच्छति जनः सहसा ग्रहीतुं। वक्तुं गुणान् गुणसमुद्रससागकान्तान् कस्ते क्षमः सुरगुरुप्रतिमोऽपि भूत्या। कल्पान्तकालपवनोद्वतनक्रचक्रं को वा तरितुं लमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः। प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रं नाभेति किं निजशिशोः परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मां। यत्कोकिलखिलमधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरे कहेतु। त्वत्संस्तवेन भवसन्ततिसन्निबद्धं पापं क्षणाशयमुपैति शरीरभाजम्। आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव सार्वरमन्धकारम्। मत्वेति नाथ तव सस्तवनं मयेदमारभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति शतां नलिनेन्दलेषु मुक्ताफलद्युतिमुपैति ननूदबिन्दु। आस्तां तव स्तवनमस्तसमस्तदोषं त्वत्सङ्गतापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणे कुरुते प्रभेव पद्माकरेषु जलजानि विकासभाञ्जि। नात्यद्भुतं भुवनभूषणभूतनाथ भूतेर्गुणैर्भुवि भवन्तमभीष्टुवन्त। तुल्या भवन्ति भवतो ननु तेन किन्वा भूत्याश्रितं यह्यनात्मसमं करोति। दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र दोषमुपयाति जनस्य चक्षुः। पीत्वा पयःशशिकरद्युतिदुग्धसिन्धोः क्षारं जलं जलनिधेरसितुं क इच्छेत्। एषान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत। तावन्त एव खलु ते प्रणव्य पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्व ते सुरनरोरगनेत्रहारे निःशेषनिर्जितजगद्धृदयोपमानम्। बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डलशशाङ्ककलाकलापशुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति। ये संश्रिताः त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गं। कल्पान्तकालमरुताचलिताचलेन किं मदराद्रिशिखरं चलितं कदाचित्। निर्धूमवतिरपवर्जिततेलपूरकृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां दीपोऽपरस्त्वमसि नाथ जगत्प्रकाश। नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोषि सहसा युगपच्चगन्ति। नभोधरोदरनिरुद्धमहाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानं। विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बम्। किं शर्वरीषु शशिना हि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ। निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरे जलभारनम्रे। ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु। तेजस्फुरन्मणिषु याति यथा महत्त्वं नैवं तु काच सकले किरणाकुलेऽपि। मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्य कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां शतानि शतशो जनयन्ति पुत्रां नान्यासु तं त्वदुपमं जननी प्रसूता। सर्वा दिशो ददति भानि सहस्ररश्मिं प्राचेव दिग्जनयति स्फुरदंशुजालम्। त्वामामनन्ति मुनयः परमं पुमांसमादित्यवर्णममलं तमसः पुरस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवपदस्य मुनीन्द्रपन्था। त्वामाव्ययं विभुमचिन्त्यमसङ्खमाद्यं ब्रह्माणमीश्वरमनन्तमननङ्गकेतुं। योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्त। बुद्धस्त्वमेव विभुताचितबुद्धिबोधा त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वा। धातासि धीरशिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवान् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्त्रिजगत परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषे त्वं संसृतो निरवकाशतया मुनीश। दोषैरूपातविविधाश्रयजातगर्वे स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उच्चैरशोकतरुसंसृतमुन्मयूखमाभातिरूपममलं भवतो नितान्तं। स्पष्टोलसत्किरणमस्ततमो विधानं बिम्बं रवेरिव पयोधरपार्श्ववर्ति। सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुः कनकावदातं। बिम्बं वियद्विलसदसुलताविधानं तुङ्गोदयाद्रिशिरसीव सहस्ररश्मि। कुन्दावदातजलचामरचारुशोभं विभ्राजते तव वपुः कलद्योतकान्तम्। उद्यच्च शाकशुचिनिर्झरवारिधारं मुचे तटं सुरगिरेरिव शान्तकुम्भं। छत्रत्रयं तव विभाति शशाककान्तमुच्चे स्थितं स्थगितभानुकरप्रतापं। मुक्ताफलप्रकरजालविवृद्धशोभं प्रख्यापय त्रिजगतः परमेश्वरत्वं। गम्भीरतारवपूरितदिग्विभागस्त्रैलोक्यलोकशुभसङ्गमभूतिदक्ष। सधर्मराजयघोषणाघोषकसन् खेदुन्दुभिध्वनति ते यशसः प्रवादि। मन्दारसुन्दरनमेरुसुपारिजातसन्तानकादिकुसुमोत्करवृष्टिरुद्धा। गन्धोदबिन्दशुभमन्दमरुत्प्रयाता दिव्या दिव पतितते वचसां ततीर्वा। सुभद्प्रभवलयभूरिविभाविभोस्ते लोकत्रयद्युतिमतां द्युतिमाक्षिपन्ति। प्रोद्यद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्या जयतमपि निशामपि सोमसौम्यं। स्वर्गापवर्गगममार्गविमार्गणेष्ट सधर्मतत्त्वकथनैकपटुस्त्रिलोक्या। दिव्यध्वनिर्भवति ते विशदार्थसर्वभाषास्वभावपरिणामगुणैः प्रयोज्य। उन्निद्रहेमनवपङ्कजपुच्छकान्तिभर्युल्लसन्नखमयूखशिखाभिरामो। पादोपदानि तव यत्र जिनेन्द्र धत्त पद्मानि तत्र विबुधा परिकल्पयन्ति। इत्थं यथा तव विभूतिरभूज्जिनेन्द्र धर्मोपदेशनविधो न तथा परस्य। यादृक्प्रभादिनकृतबृहतान्धकार तादृक्कृतो ग्रहगणस्य विकासिनोऽपि। चोदन्मदाविलविलोलकपोलमूलमत्तभ्रमद्भ्रमरनादविवृद्धकोपम्। ऐरावता भमिभमुद्धतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानां। भिन्नेभकुम्भगलदुज्ज्वलशोणिताक्तं मुक्ताफलप्रकरभूषितभूमिभाग। बद्धक्रमक्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंश्रितं ते। कल्पान्तकालपवनोद्वतवीनकल्पं दावानलं ज्वलितमुज्ज्वलमुस्फुलिङ्गं। विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं शमयत्यशेषम्। रक्ते क्षणं समदकोकिलकण्ठनीलं क्रोधोद्वतं फणिनमुत्फणमापतन्तम्। आक्रामति क्रमयुगेन निरस्तशङ्कस्त्वन्नामनागदमनिरधि यस्य पुंस। वल्गतुरङ्गगजगर्जितभीमनादमाचो बलं बलवतामपि भूपतिनाम। उद्यदिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात्मयि वासुविदामुपैति। कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुरयोद्धभीमे। युद्धे जयं विजितदुर्जे जेयपक्षस्त्वत्पादपङ्कजवनाश्रयिणो लभन्ते। अभोनितो क्षुभितभीषणनक्रचक्रपाठिनपीठभयदोल्बणबाणवाग्नो रङ्गतरङ्गशिखरस्थितयानपाश्रासं विहाय भवतः स्मरणात् व्रजन्ति। उद्भूतभीषणजलोदरभारभुग्यां शोच्यां दशामुपगताच्युतजीवितासा त्वत्पादपङ्कजरजोऽमृतदिग्धिदेहामर्त्या भवन्ति मकरध्वजतुल्यरूपा। आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिकृष्टिजङ्गा त्वन्नाममन्त्रमनिशं स्मरन्तः सद्यः स्वयं विगतबन्धभया भवन्ति। मत्तद्विपेन्द्रमुखराजदवानलाहि सङ्ग्रामवारिधिमहोदरबन्धनोत्थं तस्यासु नाशमुपयाति भयं भियेव यस्तावकं स्तविममिमतिमानधीते। स्तोत्रस्रजं तव जिनेन्द्रगुणैः निबद्धां भक्त्या मया रुचिरवर्णविचित्रपुष्पां धत्ते जनो य इह कण्ठगतामजस्रं तं मानतुङ्गमवसासमुपैति लक्ष्मी। तं मानतुङ्गमवसासमुपैति लक्ष्मी। बोलिए श्री आदिनाथ भगवान की जय। श्री मानतुंगाचार्य श्री स्वामी की जय।